अस्मत् श्री गुरुचरणारविन्दाभ्यां नमः। श्री रामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविदुः वलयकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। अद्य पृथ्वीनिरूपणम् अवशिष्टं भागं पश्यामः। तेषां च अवयवधारायाः अनन्तत्वे मेरुसर्षपयोरपि साम्यप्रसङ्गः। अवयवत्वं कथं सिद्ध्यति इति अवयवत्वसिद्धिः अस्माभिः दृष्टमेव। तेषां च अवयवधारायाः तेषाम् अवयवधारा वर्तते खलु, तस्य अनन्तत्वं वर्तते, अन्तः इति किञ्चित् नास्ति। तदा सति मेरुसर्षपयोः अपि साम्यप्रसङ्गः, मेरुपर्वतस्य सर्षपस्यापि साम्यप्रसङ्गः, साम्यता वर्तते खलु इति। यदा परमाणुः इति यदि निश्चित्य एकं न वदामः, विश्रान्तिस्थानमेव नास्ति, परमाणुवत् अवयवं कल्पयामः, तस्य अवयवः तस्य अवयवः तस्य अवयवः तस्य अवयवः इति गच्छन्नेव वयं वदामः चेत् परमाणुः तत्र नास्ति इति एवमेव गच्छामः चेत् तदा सर्षपः अस्ति, सर्षपस्य अवयवः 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 इति यावत्पर्यन्तं वयं गन्तुमिच्छामः तावत्पर्यन्तं मेरुपर्वतस्यापि गन्तुं शक्यते। तावत्पर्यन्तं तस्य अवयवः तस्य अवयवः तस्य अवयवः तस्य अवयवः एवं तदा मेरुसर्षपयोः साम्यप्रसङ्गः स्यात्। यदि तदारभ्य यदि द्वयमपि उत्पद्येत तत्र अपकृष्टम् उत्कृष्टम् इति भवितुम् अर्हति वा इति चिन्तनीयं भवति, तत्र साम्यप्रसङ्गः भवति। अतः क्वचित् विश्रामः लक्ष्यम्। अतः अवयवधारायां क्वचित् यदि एतावत् पर्यन्तमेव इति विश्रामः तत्र वाच्यः। यत्र विश्रामः तत्र नित्यत्वं साधनीयं। यत्र विश्रामः वयं वदामः विश्रामः इति, तत्तु नित्यः एव भवेत् चिन्तनीयमपि भवति। यदि तस्य अनित्यत्वे यदि अनित्यत्वम् इति वदामः, विश्रामस्यापि तत्र स्थानस्य वयम् अनित्यत्वं वदामः तस्य परमाणुः, तदा समवेतत्वं न भवति। यतः समवायसम्बन्धेन खलु वर्तते सर्वमपि तत्र। यदि तस्यापि अनित्यत्वं वदामः चेत् तस्य समवायसम्बन्धेन किञ्चित् नोत्पद्यते, समवेतं न भवति। तस्य अनित्यत्वे समवेत भावकार्योत्पत्ति प्रसङ्गः। भावकार्योत्पत्ति इत्युक्ते द्रव्यगुणकर्मसु वर्तते भावरूपवत् तत्र वर्तते। तस्य अतः तस्य नित्यत्वमपि वाच्यं भवति। यदा यत्र विश्रामः वाच्यः तत्रैव नित्यत्वमपि वाच्यं भवेत्। महत्परिमाणतारतम्यस्य गगनादौ विश्रान्तत्वमिव अणुपरिमाणतारतम्यस्यापि क्वचित् विश्रान्तत्वम् अस्ति इति तस्य परमाणुत्वसिद्धिः। महत्परिमाणतारतम्यं, तरम् इत्युक्ते ग्रेटर्, तमम् इत्युक्ते ग्रेटेस्ट् डिग्रीस्। तदा महत्परिमाणतारतम्यं, गगनादौ महत्परिमाणतारतम्यम् अस्माभिः उक्तम्। एतावत् पर्यन्तं गगनमस्ति, गगनं सर्वत्र व्याप्य तिष्ठति, तत्तु तत्र विश्रामः अस्ति। अतः तत्र विश्रान्तत्वम् उक्तं महत्परिमाणतारतम्यं। तथैव अणुपरिमाणतारतम्यस्यापि क्वचित् विश्रामः वाच्यः एव भवेत् खलु। अतः तदा उक्ते सति यः विश्रान्तत्वम् अस्माभिः निश्चितं भवति तस्य परमाणुत्वसिद्धिः, तत्रैव तस्य परमाणुत्वसिद्धिः एवं विधेन वर्तते इति उक्तम्। न च त्रसरेणावेव विश्रामः अस्ति इति वाच्यं। यावत्पर्यन्तं तदा परमाणुपर्यन्तं किमर्थं गतं, त्रसरेणपर्यन्तमेव उक्तं सम्यक् अस्ति खलु। यतः तदारभ्य एव द्रष्टुं शक्यते खलु, प्रत्यक्षरूपेण त्रसरेणुम् आरभ्य एव द्रष्टुं शक्यते। तस्य अवयवः इति ज्वणकं परमाणु इति गन्तव्यं किमर्थम् इत्युक्ते त्रसरेणुः सावयवः चाक्षुषद्रव्यत्वात् घटवत् इत्यनुमानेन तदवयवसिद्धौ। परमाणुः अवयवसिद्धिः नास्ति, परमाणुः नास्ति, परमाणुम् आरभ्य अवयवाः उत्पद्यन्ते तत्र। यदि त्रसरेणुः अस्ति चेत् त्रसरेणुः पक्षे भवति, सावयवः साध्यं भवति, चाक्षुषद्रव्यत्वात् हेतुः भवति, घटवत् इति उदाहरणं दृष्टान्तं भवति। एवम् अनुमानेन त्रसरेणुः सावयवः इति तदवयवसिद्धिः भवति। अतः स एव परमाणुः इति वक्तुं न शक्यते। सावयवः सः सावयवः, त्रसरेणोः अवयवाः अपि सावयवाः, त्रसरेणोः ये अवयवाः ते अपि सावयवाः महदारम्भकत्वात्। यतः
प्रसरेण प्रभृति एव महत् आरम्भकं वर्तते। महत् आरम्भकम् इत्युक्ते महत्त्वम् अस्ति इति कारणात् चाक्षुषगोचरं भवति इति कारणात् कपालवत् तद् एतदपि अनुमानमेव। त्रिसृणाः अवयवाः इति अस्माभिः पक्षः, सावयवाः इति साधनीयं भवति। महदारम्भकत्वात् इति हेतुः कपालवत् इति दृष्टान्तम् अस्ति इति अनुमानेन तद् अवयवसिद्धेः। ये अनुमानेन एवं तत्र अवयवसिद्धिः वर्तते त्रिसृणुः। अतः तदा तत्र विश्रामः न वाच्यः भवति इति। न चेदम् अप्रयोजकं भवान् किं वदति? अत्र तु अनुकूलतर्कः एव तर्कः एव न दृश्यते इत्युक्ते तदा वदति चाक्षुषद्रव्यत्वं यदि सावयवत्वाद्व्यभिचारी स्यात्। भवान् वदति खलु चाक्षुषद्रव्यत्वं सावयवव्यभिचारी एवं न स्यात्। व्यभिचारी इत्युक्ते हेतुरस्तु साध्यं मास्तु। हेतुः किं? महदारम्भकत्वं मास्तु, सावयवत्वं मास्तु, साध्यं सावयवत्वं खलु। एवं वदति चेत् यदि चाक्षुषद्रव्यत्वं यदि सावयवत्वव्यभिचारी स्यात् तर्हि सावयवत्वव्याप्य अनेकद्रव्यत्वव्याप्य अपकृष्टमहत्वव्याप्यं न स्यात्। यतः त्रस्रेणुम् अपकृष्टपरिमाणरूपेण वयं वदामः। यतः तत्तु विभुपरिमाणादपि अतिरिक्तम् अपकृष्टपरिमाणत्वं। किमर्थम् इत्युक्ते अनेकद्रव्यत्वव्याप्यत्वात्। अनेकद्रव्यं तत्र अनेकद्रव्यान् प्रयोजयति तदेव। अतः यदि चाक्षुषद्रव्यत्वं यदि सावयत्वव्यभिचारे सावयत्वं तत्र नास्ति चेत् किं भवति? सावयत्वव्याप्य अनेकद्रव्यत्वव्याप्य अपकृष्टमहत्वव्याप्यं न स्यात् खलु। किन्तु एवं न दृश्यते। चाक्षुषद्रव्यत्वं सावयत्वव्याप्यमपि भवति, चाक्षुषद्रव्यत्वम् अनेकद्रव्यत्वव्याप्यं, तेन अनेकद्रव्याणि उत्पद्यन्ते एव, अपकृष्टमहत्वव्याप्यमपि भवति, सर्वेषां दृष्टिगोचरमपि भवति। अतः अत्र न व्यभिचारः इत्युक्तम्। अपकृष्टमहत्वं प्रति अनेकद्रव्यत्वस्य प्रयोजकत्वात् त्रस्रेणौ यः अपकृष्टमहत्वं वर्तते तत् द्रव्यत्व अनेकद्रव्यत्वस्य प्रयोजनं प्रयोजयति। न च एवं क्रमेण तद् अवयवधारापि सिद्ध्येत्। एवमेव तद् अवयवधारा तस्य अवयवः तस्य अवयवः इत्यपि सिद्ध्येत् इति न वाच्यं। किमर्थम्? अनवस्थाभयेन तद् असिद्धेः। तत्र तस्य अवयवः तस्य अवयवः तस्य अवयवः अनन्तत्वे इति प्रथममेव उक्तं खलु। तदा अनवस्थाभयम् अनवस्थादोषः स्यात्, तद् असिद्धिः। तत्र असिद्धिः जायते। अनवस्थादोषः इत्युक्ते हेतु प्रामाणिकत्वं न वर्तते, प्रामाणिकरूपेण तत् स्वीकर्तुं न शक्यते। एवं परमाणुसाधनम् एवम् आसीत्। परमाणुः एवं सिद्ध्यति। सा च त्रिधा भवेत् देहम् इन्द्रियं विषयस्तथा। सा च इति पूर्वकारिकायाम् उक्तं नित्या च सा सैव अवयवयोगिनी अनित्या सा इति। अतः अनित्या सा पृथिवी त्रिधा भवेत्, त्रिविधं भवेत्। देहम् इन्द्रियं विषयः एवं शरीरेन्द्रिय विषयभेदात् पुनः त्रिविधम् इत्युक्तमेव खलु। योनिजादिर्भवेत् देहम् इन्द्रियं घ्राणलक्षणम्। देहं किं भवेत्? योनिजादिः। योनिज आदिपदेन योनिजम् अयोनिजं द्विविधं भवेत् देहम्। इन्द्रियं घ्राणलक्षणम्, इन्द्रियं भवेत् घ्राणम् इत्युक्तं। सा चेति। सा च इत्युक्ते अनित्या पृथिवी कार्यरूपा पृथिवी त्रिविधा शरीरेन्द्रिय विषयभेदात्। तत्र देहम् उदाहरति योनिजादिः इति। योनिजम् अयोनिजम् इति च अर्थः। योनिजमपि द्विविधं भवति। योनिजं कथं द्विविधं भवति इत्युक्ते जरायुजम् अण्डजम्। प्रथमं जरायुजम् इत्युक्ते गर्भे यः जायते सः जरायुजः भवति। तत् जरायुजं भवति। यदा अण्डे गर्भात् अण्डः जायते, अण्डात् पुनः जायते चेत् अण्डजं भवति। एवं योनिजमेव भवति, अण्डजमपि योनिजमेव भवति। जरायुजं मनुष्याणाम् उत्पत्तिः गर्भाशयेन भवति इति कारणात् जरायुजाः भवन्ति। अण्डजं सर्पादीनाम् अतः पक्षिणामपि जरायुजम् अण्डजं भवति, अण्डेन उत्पद्यन्ते इति। अयोनिजं स्वेदज उद्भिज्जादिकम्। अयोनिजम् इत्युक्तं खलु। तत्र किम् उत्पद्यन्ते इति चेत् स्वेदात् उत्पद्यन्ते उद्भिज्जाः। पृथिवीम् अङ्कुरादि उत्पत्तिः भवति खलु। पृथिवीं उद्भित्य ये प्ररोहन्ति ते उद्भिज्जाः भवन्ति। स्वेदजाः कृमिदंशाद्याः
उद्भिज्जाः तरुगुल्माद्याः स्वेदजाः कृमिदंशाद्याः कृमिकीटादीन जन्मतु स्वेदजाते स्वेदेन जायन्ते उद्भिज्जाः इत्युक्ते भूमिं पृथिवीम् उद्भिज्य ये जायन्ते तरुः लता गुल्मा एतादयः नारिकेणां शरीरम् अप्ययोनिजं नरकलोके या स्वर्गलोके तेषां शरीरमपि अयोनिजमेव इति उक्तमस्ति मनुष्यादिशरीराणां पार्थिवत्वे किं मानम् इति वाच्यं शरीरविषये आगच्छति मनुष्याणां शरीरे पार्थिवत्वम् अस्ति इति प्रमाणम् इति तदा गन्धादिमत्वस्यैव प्रमाणत्वात् गन्धवत्वं पृथिव्याः लक्षणं मनुष्यशरीरे गन्धवत्वं वर्तते अतः मानुषादिशरीराणामपि पार्थिवत्वं वर्तते इति न च क्लेष्मा ऊष्मादेः उपलम्भात् आप्यत्वादिकमपि स्यादिति वाच्यम् अस्माकं शरीरे स्वेदः भवति किल स्वेदः भवति ऊष्मादिरपि लभ्यते एवं श्वासप्रक्रिया तदा तेषां सत्त्वे तत् आप्यादिकं जलीयं न भवति वा इति न वाच्यं यतः तदा सति जलत्वपृथिवीत्वादिना सङ्करप्रसङ्गात् यदि तदा वदामः जलीयं शरीरं पार्थिवं शरीरम् इति जलत्वपृथिवीत्वादिना तत्र सङ्करदोषः स्यात् सङ्करप्रसङ्गत्वं वर्तते अतः एवं न वक्तव्यं न च तर्हि जलीयत्वादिकमेव अस्तु तथा सति जलीयं शरीरम् इति वदतु भवान् पार्थिवं शरीरमिति किं वदति न तु पार्थिवत्वमिति वाच्यम् इति क्लेदादीनां यतः वयं पार्थिवं वदामः क्लेदादीनां विनाशेते यदि श्वेतः नश्यते तदनन्तरमपि शरीरत्वं वर्तते शरीरत्वेन प्रत्यभिज्ञा भवति तत्र गन्धादीनाम् उपलब्धिरपि भवति गन्धादि उपलब्धिः भवति अतः पृथ्वीत्वसिद्धिः तत्र वर्तते तेन पार्थिवशरीरे जलादीनां निमित्तत्वमात्रं भवति तदा पार्थिवशरीरे पञ्चभूतानि सन्ति एव किन्तु पार्थिवत्वमेव मुख्यतया वर्तते तत्र अधिकतरं पार्थिवत्वमेव अतः जलादीनां जल तैजस वायुवादीनां तु तत्र निमित्तकारणत्वमेव समवायकारणत्वमेव तु पृथ्वीत्वमेव भवति इति ज्ञातव्यम् अस्ति शरीरत्वं न जातिः पृथिवीत्वादिना साङ्कर्यात् शरीरत्वं जातिः न भवति यदा पृथ्वीत्वादिना साङ्कर्यात् यदा पृथ्वीत्वे शरीरत्वे पृथ्वीत्वम् अस्ति शरीरं विहाय पृथ्वीत्वे घटादिकमपि वर्तते अतः शरीरत्वं न जातिः भवति साङ्कर्यात् किन्तु चेष्टाश्रयत्वं तर्हि शरीरत्वं नाम किम् इत्युच्यते चेष्टाश्रयत्वं यत्र चेष्टा भवति तदेव शरीरः इति वृक्षादीनामपि चेष्टाश्रयत्वान्न व्याप्तिः वृक्षादीनां चेष्टा कुत्र अस्ति तत्र अव्याप्तिः खलु इति वा न वृक्षादीनामपि चेष्टा भवति कथं ज्ञायते यदि उदकं ददामः पादैः पिबति खलु तदेव पादपम् इति वर्तते उक्तमस्ति अतः वृक्षमपि उदकं पिबति यदा सूर्यरश्मिः स्यात् तर्हि सूर्यम् अभिमुखं कृत्वैव तत्र वर्तते एतादृशां वृक्षादीनामपि चेष्टाश्रयत्वं तत्र वर्तते एव इति न च वृक्षादेः शरीरत्वे किं मानम् इति वाच्यं वृक्षादीनां शरीरत्वम् अस्ति इति कथं जायते इति न वाच्यं यतः व्यासोक्तिः अस्ति खलु गुरुं हुङ्कृत्य तुङ्कृत्य विप्रं निर्जित्य वारणी श्मशाने जायते वृक्षः कण्ठगृध्रादिसेवितः इति व्यासस्य श्लोकः अस्ति यः गुरुं हुङ्कृत्य तदा तुङ्कृत्य निरश्यति तदा वादे विप्रं जयति तेषां जन्म श्मशाने वृक्षरूपेण भवति कङ्कगृध्रादिसेवितः वृक्षः भवति इति उक्तम् अतः तेषामपि शरीरत्वं तदपि जीवात्मा एव खलु अतः जीवात्मनः पुनः जन्म भवति वृक्षादिरूपेण तत्रापि वर्तते एव शरीरत्वं वर्तते एव इति आध्यात्मिकवायुसम्बन्धस्य प्रमाणत्वात् तत्र किं प्रमाणम् इत्युक्ते आध्यात्मिकवायुः इत्युक्ते प्राणवायुः तत्रापि अस्ति खलु तत्रैव किं मानं प्राणवायुः अस्ति इति कथम् उच्यते भवद्भिः तत्र प्रमाणं किम् इत्युक्ते भग्र क्षत संरोहणादिना तदुन्नयनात् यदि वृक्षः भग्नः भवति क्षतः भवति तथापि पुनः संरोहति प्राणवायुं विना एवं न भवति अतः प्राणवायुः तत्र वर्तते एव इति यदि हस्तादौ शरीरव्यवहारः न भवति तदा अन्त्यावयवत्वेन विशेषणीयं यदि मूर्छास्थितिः स्यात् अन्यत् स्यात् हस्तः एव न स्यात् हस्तादीनां
हस्तादौ हस्तचरणादौ यदि चेष्टा न भवति चेत् तदा अन्त्यावयवित्वेन विशेषणीयं पूरा अवयवम् अन्त्यावयवित्वं मानुषशरीरं तदेन विशेषणीयं न च यत्र शरीरे चेष्टा न जाता तत्र अव्याप्तिरिति वाच्यं यत्र मृतशरीरे वा मूर्छितशरीरे वा चेष्टा नास्ति तत्र अव्याप्तमिति न वाच्यं तादृशे प्रमाणाभावात् तादृशविषयेषु प्रमाणः एव नास्ति अथवा वयं किं वदामः चेष्टावत् अन्त्यावयविवृत्ति द्रव्यत्वव्याप्य जातिमत्वं यत्र चेष्टा वर्तते तादृशचेष्टावद् वर्तते अन्त्यावयवे वर्तते च तत्र तादृशद्रव्यत्वव्याप्य जातिमत्वं स्वीकुर्मः वदामः परिष्कारं कुर्मः अन्यथा अन्त्यावयवी मात्रवृत्तिचेष्टावद्वृत्ति जातिमत्वं वा तत् यदि चेष्टा हस्तः न चलति पादः अपि न चलति श्वासप्रक्रिया तु भवत्येव रक्तप्रसरणं तु भवत्येव जीर्णप्रक्रिया तु भवत्येव अतः अन्त्यावयवी मात्रवृत्ति शरीरमात्रवृत्ति चेष्टावद्वृत्ति जातिमत्वं वा तत् एवमपि वक्तुं शक्यते तदा मानुषत्वादीनां कथं तत्र प्रमाणं यस्य कस्यापि जन्म भवेत् सः मनुष्यः इति वदामः खलु प्रथमं मनुष्यः तदनन्तरं ब्राह्मणः वैश्यः शूद्रः क्षत्रियः किमपि भवेत् तदनन्तरं देवदत्तः चैत्रः मैत्रः किमपि भवेत् तदेव मानुषत्व चैत्रत्व आदिजातिम् आदाय लक्षणसमन्वयः एवं न च नृसिंहशरीरे कथं लक्षणसमन्वयः भवतु भवतां वाक्यं नरजातिः वयम् अङ्गीकुर्मः शरीरत्वे जाति नास्ति नरजातिः अङ्गीकुर्मः किन्तु नृसिंहशरीरमस्ति खलु तादृशशरीरम् अन्यस्य कस्यापि न भवति तत्र कथं जातिः सम्भवेत् तत्र नृसिंहत्वस्य एकव्यक्तिवृत्त्या जातित्वाभावात् एकव्यक्तिरेव अस्ति खलु तत्र जातित्वं कथं सिद्ध्यति तदैव जलीय तैजसा शरीरवृत्तितया देवत्वस्यापि जातित्वाभावात् जलीयशरीरं वर्णलोके प्रसिद्धं तेजसशरीरम् आदित्यलोके प्रसिद्धं तादृशदेवानामपि जातित्वाभावमेव वक्तव्यं यतः तत्रापि एकजातिवृत्तित्वं तत्रापि एकव्यक्तिवृत्तित्वमेव वर्तते वा इति तस्य अनुमानेन उक्तं तदा कल्पभेदेन नृसिंहशरीरस्य नानात्वेन नृसिंहत्वजात्या लक्षणसमन्वयात् कल्पे कल्पे यदा नृसिंहावतारः भवति तदा नानात्वं सिद्ध्यति तदा जातिरपि सिद्ध्यति इति पार्थिवशरीरनिरूपणम् आसीत् यदा चेष्टावत्वं शरीरत्वं नाम चेष्टावत्वं प्रवक्तुं खलु तत्र किञ्चित् अतिव्याप्तिवारणं वक्तव्यमासीत् मया विस्मृतम् इदानीं वदामि तत्र घटे अतिव्याप्तिवारणाय चेष्टा वदेत् अन्यथा घटेपि पृथिवीत्वं वर्तते खलु तत्रापि शरीरत्वं वर्तते खलु इति घटे शरीरत्वं वा इत्युक्ते तत्र चेष्टा नास्ति अतः एव शरीरत्वं नास्ति अतः चेष्टावत् इति उक्तं करपादादौ अतिव्याप्तिवारणाय तत्रैव उक्तम् आसीत् यदि शरीरे हस्तपादादौ इत्युक्तं यदि करपादादौ अवयवस्य यदि शरीरम् अवयवः चेत् अवयवस्य अवयवः करं पादमपि भवितुमर्हति करपादादौ अतिव्याप्तिवारणाय एव शरीरस्य अन्त्यावयवित्वम् इति उक्तम् आसीत् तदेव चेष्टावत्वं सर्वदा समवायसम्बन्धेनैव अस्माभिः बोध्यं भवति अन्यथा कालिकसम्बन्धेन तत्र अतिव्याप्तिः भवेत् तदेव यदा वयं वदामः इदानीम् इन्द्रियविषये किञ्चित् पश्यामः इन्द्रियम् इति घ्राणेन्द्रियं पार्थिवम् इत्यर्थः पृथिवीभागे पुनः त्रिविधा शरीर इन्द्रियविषये भेदातिथ्यं शरीरविषये उक्तम् आसीत् इदानीम् इन्द्रियविषये वदति घ्राणेन्द्रियं पार्थिवम् इति वदति घ्राणेन्द्रियं पार्थिवम् इत्युक्ते पार्थिवत्वं कथम् इति चेत् पार्थिवत्वस्य प्रमाणं किं कथम् इत्युक्ते इत्थम् अनुमानं दर्शयति घ्राणेन्द्रियं पार्थिवं
रूपादिषु मध्ये गन्धस्यैव अभिव्यञ्जकत्वात् कुङ्कुमगन्धाभिव्यञ्जक गोघृतवत् इति घ्राणेन्द्रियं पक्षः पार्थिवं निरूपणीयं साध्यं रूपादिषु मध्ये गन्धस्यैव अभिव्यञ्जकत्वात् इति हेतुः कुङ्कुमगन्ध अभिव्यञ्जक गोघृतवत् इति दृष्टान्तः। यदा गोघृतेन कुङ्कुमगन्धः अभिव्यञ्जकं भवति तत् दृष्टान्तेन अत्र दत्तम् आसीत्। एवं घ्राणेन्द्रियं पार्थिवं भवति इति तत्र साधितं, किन्तु न च दृष्टान्ते स्वीयरूपादि व्यञ्जकत्वात् असिद्धिः इति वाच्यं। भवान् किम् उक्तवान्? रूपादि अव्यञ्जकत्वे सति गन्धव्यञ्जकत्वम् एव खलु घ्राणेन्द्रियस्य लक्षणम्, अतः एव घ्राणेन्द्रियपार्थिवत्वं सिद्ध्यति खलु। अतः रूपादि अव्यञ्जकत्वे सति इति भवता उक्तं खलु, रूपादिषु मध्ये गन्धस्यैव अभिव्यञ्जकत्वात्। यदा एवं वदामः तत्र कुङ्कुमगन्धाभिव्यञ्जक गोघृतवत् इत्युक्ते गोघृते तु रूपम् अस्ति खलु, स्वीयरूपं तु व्यञ्जयत्येव खलु। तत्तु यद्यपि परकीयरूपं न व्यञ्जयति, स्वीयरूपं तु व्यञ्जयत्येव खलु इति कुङ्कुमगन्धः, किन्तु रूपं मध्ये गोघृते रूपं वर्तते खलु इति तत्र पूर्वपक्षिणां वादः। तदा परकीयरूपादि अव्यञ्जकत्वस्य तदर्थत्वात् तस्य अर्थः एवं नास्ति। रूपादि अव्यञ्जकत्वे इत्यस्य अर्थः किं भवति? परकीयरूपादि अव्यञ्जकत्वं। स्वीयरूपं भवतु, स्वीयरूपस्य अभिव्यञ्जकं भवतु, किन्तु परकीयादि रूप अव्यञ्जकत्वे सति गन्धस्य अभिव्यञ्जकत्वं तत्र घ्राणेन्द्रियस्य लक्षणं, तेन घ्राणेन्द्रियं पार्थिवम् इति सिद्ध्यति। न च नवसरावगन्धव्यञ्जकजले अनैकान्तिकत्वम् इति वाच्यम्। एवं नवसरावगतजलं वर्तते, नवघटे सरावगतजलं वर्तते, तत्र यवादिपिष्टे परकीयमधुरक्षारादिरपि व्यञ्जकं भवति खलु। तद् परकीयातः परकीय रसं व्यञ्जयति खलु। रूपादि अव्यञ्जकत्वे रूपरसमपि भवति, रूपादि इति आदिशब्देन। तदा परकीयरसम् अभिव्यञ्जयति खलु। तत् यवादिपिष्टे परकीयमधुरक्षारादिरसव्यञ्जकत्वं वर्तते खलु। तत्र कथम् इत्युक्ते तत्र परकीयरसादिज्ञानजनकत्वे सति रूपाद्यव्यञ्जकत्वे सति गन्धव्यञ्जकत्वं घ्राणस्य लक्षणं, घ्राणेन्द्रियस्य लक्षणम् इति वक्तव्यम् आसीत् तत्र। तदा सत्तुरसात् तस्य सत्तुरसाभिव्यञ्जकत्वात् न च नवसरावगन्धव्यञ्जकजले अनैकान्तिकत्वम् इति वाच्यं, तस्य सत्तुरस अभिव्यञ्जकत्वात्। यद्वा परकीय इति न देयम्, यदि वयं वदामः परकीय इति न दातव्यं, तदा तु अन्यत् दृष्टान्तं स्वीकुर्मः। वायु उपनीतसुरभिभागानां दृष्टान्तत्वसम्भवात् वायु उपनीतसुरभिभागात् इति वयं दृष्टान्तं स्वीकुर्मः चेत् परकीय इति वक्तुमपि तत्र आवश्यकता नास्ति इति। अतः न च घ्राणेन्द्रियसन्निकर्षे, घ्राणेन्द्रिये यदा घ्राणेन्द्रियस्य लक्षणं किं? रूपादि अभ्यञ्जकत्वे सति गन्धस्यैव अभिव्यञ्जकत्वम् इत्युक्तं खलु। घ्राणेन्द्रियसन्निकर्षेणापि यदा सन्निकर्षः घ्राणेन्द्रियेण सन्निकर्षः भवति तदापि गन्धे एवमेव भवति खलु। तत्र सन्निकर्षे अतिव्याप्तिः स्यात् खलु। कस्यापि इन्द्रियस्य वयं वदामः चेत् तस्य सन्निकर्षेणापि तदेव अतिव्याप्तिः स्यात्। अतः घ्राणेन्द्रियसन्निकर्षस्य गन्धमात्र अभिव्यञ्जकत्वात् तत्र व्यभिचारः इति न वाच्यम्। किं करणीयं? द्रव्यत्वे सति इति विशेषणं। द्रव्यत्वे सति रूपादि अव्यञ्जकत्वे सति गन्धस्यैव अभिव्यञ्जकत्वात् इति वदामः चेत् सन्निकर्षे द्रव्यत्वं नास्ति खलु, द्रव्यत्वे सति इति विशेषणेन तत्र अतिव्याप्तिः वारिता भवति इति पार्थिव इन्द्रियनिरूपणम् आसीत्। विषयम् आह, शरीरम् इन्द्रियम्, इदानीं विषयः। विषयः इत्युक्ते किम्? उपभोगसाधनं सर्वं विषयः। यद्यपि वयं
उपभोगं कुर्मः तत्तु विषयः एव सर्वमेव कार्यजातम् अदृष्टादीनं सर्वमेव कार्यजातं यदि कार्यः उत्पद्यते तत् अदृष्टेनैव उत्पद्यते यत् कार्यं यद् अदृष्टादीनम् अदृष्टम् इत्युक्ते अस्माकं कर्मेव धर्म अधर्मः तेन अस्माभिः किं लभ्यते तत् उपभोगं साक्षात् परम्परया वा जनयत्येव बीजप्रयोजनाभ्यां विना कस्यचित् उत्पत्तिः अस्ति इति न हि बीज यत्र न हि अस्ति न हि बीजप्रयोजनाभ्यां विना कस्यचित् उत्पत्तिः अस्ति बीजं प्रयोजनम् एतद्वयं विना उत्पत्तिरेव कस्यचिदपि न भवति तेन व्यणुकादि ब्रह्माण्डान्तं परमाणुं विहाय व्यणुकप्रभृति ब्रह्माण्डपर्यन्तं सर्वमेव विषयः तत्तु वृक्षः भवतु शरीरः भवतु इन्द्रियं भवतु विषयः भवतु किमपि भवतु व्यणुकात् आरभ्य ब्रह्माण्डपर्यन्तं सर्वमपि विषयः एव इत्युक्तं तदा अस्तु एवं सति शरीर इन्द्रिय विषय भेदात् इति एतावत्पर्यन्तं प्रकारान्तरेण उपन्यासः उक्तं भवद्भिः किमर्थम् इति चेत् शिष्यबुद्धिवैसर्ज्यार्थमेव इति उक्तम् आसीत् धन्यवादाः सर्वे सन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चन